अथ श्री संकटनाशन गणेशस्तोत्र। नारद उवाच प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकं भक्तवासं स्मरे नित्य मायुष्कामर्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशैतानि नामानि त्रिसन्ध्यं यः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं परम्। विद्यार्थी लभते विद्यां धनार्थी लभते धनम् पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम्। जपेद् गणपतिस्तोत्रम् षडभिर्माशै फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयम्। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा च समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। इति श्री नारद पुराणे संकटनाशनं नाम गणेशस्तोत्रम्।